पश्यामः तत्र शब्दार्थयोः सम्बन्धः नित्यः इत्युक्तम्। शब्दार्थयोः सम्बन्धः नित्यश्चेत् अप्रामाण्यस्य प्रसक्तिर्नास्ति। शब्दो नित्यः, अर्थो नित्यः, तयोः सम्बन्धश्च नित्यः। तर्हि तत्र स्वतः प्रामाण्यं स्थापितम्। अनित्यत्वे कारणदोषः सम्भवति। अनित्यत्वे कारणं भवति, कारणस्य दोषः अप्रामाण्ये कारणं भवति। अनित्यत्वं तु नास्ति शब्दस्य अर्थस्य, तयोः सम्बन्धस्य च अनित्यत्वं नास्ति इति निराकृतं। परः पुनः सत्यं सम्बन्ध एव नास्ति शब्दार्थयोः, सा कथं नित्या भवति इति कश्चन पृष्टवान्। स्यादेतत् नैवं शब्दस्य अर्थेन अस्ति सम्बन्धः, कुतोऽस्य पौरुषेयता अपौरुषेयता वा। शब्दस्य अर्थेन सम्बन्धः एव नास्ति। अयं सम्बन्धः पौरुषेयः संकेतरूपः। तत्र तार्किकाः वदन्ति शब्दार्थ सम्बन्धः शक्तिः संकेतः इति, भगवत् संकेतः इति वदन्ति। तत्र शब्दस्य अर्थेन सम्बन्धः एव नास्ति, पौरुषेयत्वस्य अपौरुषेयत्वस्य वा का प्रसक्तिः इति तत्र वदति। इदं तु न्यायसूत्रेपि विवृतम् अस्ति, वैशेषिकसूत्रेपि उक्तम् अस्ति, परन्तु सिद्धान्तः कृतः तत्र संकेतः शब्दार्थयोः सम्बन्धः इति। तथा हि न तावत् संयोगोऽस्ति, संयोगः अत्र नास्ति। तद्भावे हि क्षुरादिशब्दोच्चारणे मुखस्य पाटनापि स्यात्। मुख्यस्य इत्यस्ति, मुखस्य इति स्यात्। पूर्णप्रदाः पाटन अनुपलब्धेश्च सम्बन्धाभावः इति न्यायसूत्रम्। अन्नम् इत्युक्तौ मुखस्य पूर्णं भविष्यति, अर्थस्य शब्दस्य च सम्बन्धः अस्ति चेत् शब्दोच्चारणं मुखेन क्रियते किल, अतः तत्सम्बन्धी यदि अन्नं तर्हि मुखं पूर्णं स्यात्। अग्निः इत्युक्ते प्रदाहः स्यात्, क्षुरम् इत्युक्तौ किं स्यात्, मुखस्य पाटनं स्यात्, छेदनं, पाटनं नाम छेदनं। न च कार्यकारणभावः, संयोगः न सम्बन्धः। संयोगः सम्बन्धश्चेत् किं भवति, शब्दः तत्र सिंहः इत्युक्तौ मुखे सिंहः आगच्छति इति, न च कार्यकारणभावः। अस्तु, कार्यकारणभावः सम्बन्धः भवति वा इति चेत् शब्दोऽपि नित्यः, अर्थोऽपि नित्यः। मीमांसकमते अर्थो नाम आकृतिः, सा नित्या। एवञ्च उभयोः शब्दार्थयोः नित्यत्वात् शब्दस्य अर्थेन सह कार्यकारणभावसम्बन्धः इत्यपि वक्तुं न शक्यते। अत्र कश्चन उक्तवान्, शब्दो नाम कः, वर्णो वा, स्फोटो वा, जातिर्वा, वर्णमात्रं शब्दो वा, स्फोटः जातिः, ज्ञानं वा शब्दः इति कश्चन विकल्पः कृतः शब्दविषये। वर्णमात्रं शब्दः इति नैयायिकाः वदन्ति, स्फोटः शब्दः इति वैयाकरणाः प्राचीनाः वदन्ति, भर्तृहरिः वदति। जातिः शब्दः इति अन्ये वदन्ति। अत्र शब्दः नाम काचन जातिविशेषः, काचन जातिः इति वदन्ति। एवं विकल्पं कृत्वा ज्ञानं शब्दः इति विकल्पः तत्र वर्तते। अनन्तरं व्यक्तिः अर्थो वा, आकृतिः अर्थो वा, तयोः सम्बन्धः अर्थो वा, अतः व्यक्तिः आकृतिः सम्बन्धः इति तेषां समुदायः अर्थो वा इति विकल्पः कृतः। कृत्वा बौद्धैः किम् उक्तं, शब्दोऽपि निरूपयितुं न शक्यते, अर्थोऽपि निरूपयितुं न शक्यते, शब्दोऽपि निरूपयितुं न शक्यते, अर्थोऽपि निरूपयितुं न शक्यते। तर्हि गौः इत्यत्र गकारः औकारः विसर्जनीयः इति सन्ति किल। गवादि आकारं विज्ञानमेव शब्दः, गकाराद्याकारं विज्ञानं शब्दः, गवाद्याकारं ज्ञानम् अर्थः। यतो योगाचारं मतं विज्ञान अतिरिक्तं किमपि वस्तु नास्ति इति। एवञ्च कार्यकारणभाव एव शब्दार्थयोः सम्बन्धः। एकविधं ज्ञानं शब्दः, अपरविधं ज्ञानम् अर्थः।
अपरविधं ज्ञानम् अर्थः भवति। एवञ्च शब्दार्थयोः शब्दार्थयोः ज्ञानस्वरूपत्वात् गकाराद्याकार ज्ञानं गवाद्याकार ज्ञानं प्रति कारणं कार्यकारणभावः शब्दार्थयोः सम्बन्धः इति अन्ये बौद्धाः। तत्र उच्यते नैवं निरालम्बन ज्ञान अनुत्पत्तेः सम्बन्धान्तरन्तु नाशंकरीयमेव इति। तत्र दोषः उच्यते निरालम्बन ज्ञानं न जायते, विषयं विना ज्ञानं कथं जायते। गकाराद्याकारं ज्ञानं कारणं, गवाद्याकारं ज्ञानं कार्यम् इत्युच्यते। निरालम्बन ज्ञानं तु न जायते एव, निरालम्बन ज्ञान अनुत्पत्तेः निरालम्बन ज्ञानं तावत् न जायते, सम्बन्धान्तरं तु नाशंकरीयमेव। अन्यः सम्बन्धः आशंकितुं शक्यते वा चेत् नाशंकितुं शक्यते। अवगम्यते वा? तत्र कार्यकारणभावः संयोगो वा सम्बन्धः उक्तः, सः सम्बन्धः न सम्भवति। अन्यः सम्बन्धः आशंकितुं न शक्यते। बौद्धमतस्य खण्डनं किं? निरालम्बन ज्ञान उत्पत्तेः। तत्र विषयं विना ज्ञानं न सम्भवति इति पूर्वमेव उक्तं। योगाचारमतखण्डनं विस्तरेण कृतं। विषयं विना ज्ञानं तु न जायते। परन्तु अत्र गवाद्याकार विज्ञानम् इत्युक्तं तत्र गवादेव अत्र सत्यं, अर्थः। परन्तु निरालम्बनम् इत्यस्य अर्थः, निरालम्बनम् इत्यस्य अर्थः कः इति चेत् बाह्यविषयः, ज्ञानव्यतिरिक्तः विषयः नास्ति, ज्ञानव्यतिरिक्तः विषयः नास्ति इत्यर्थः। निरालम्बनम् इत्यस्य ते तथैव वदन्ति, ज्ञानव्यतिरिक्तः बाह्यः विषयः नास्ति इति वदन्ति। सत्यं, परन्तु अत्र कृतप्रश्नस्य इदं समाधानं कथं भवितुमर्हति? यदि एवं वदन्ति, अत्र अर्थोऽपि ज्ञानं शब्दोऽपि ज्ञानम् इत्युक्तौ तत्र ज्ञानं कथं जायते? शब्दः ज्ञानस्वरूपः इत्युच्यते। विषयं विना कथं ज्ञानं जायते? विषयः तु ज्ञानव्यतिरिक्तः कश्चन विषयः अपेक्षितः इति यावत्। ज्ञानव्यतिरिक्तः कश्चन विषयः स्वीक्रियते चेत् स एव विषयः शब्दः इति। प्रत्यायकत्वं सम्बन्ध इति चेत् न प्रत्यायकभावः सम्बन्धः इति चेत् प्रत्यायकत्वं नाम बोधकत्वं। सम्बन्ध एव नास्ति कथं प्रत्यायकः भवति? कथं बोध्यते, कथं बोधकः भवति इति पृष्टे बोधकत्वं सम्बन्धः इति कथं वक्तुं शक्यते इति। केन सम्बन्धेन शब्दः अर्थं प्रत्याययति इति एतदेव हि निरूप्यते। तत्र प्रत्यायकत्वादेव प्रत्यायकत्वम् इति आत्माश्रयदोषः। प्रत्यायकत्वादेव प्रत्यायकत्वम् इत्युक्तौ आत्माश्रयदोषः भविष्यति। तस्मात् नास्ति सम्बन्धः। असति च सम्बन्धे, सम्बन्धः यदि न भवति वस्त्वन्तरस्य वस्त्वन्तरबोधकत्व असम्भवात्। सम्बन्धः यदि नास्ति तर्हि वस्त्वन्तरं वस्त्वन्तरबोधकं न भवति इति। सम्बन्धः नास्ति, शब्दस्य अर्थस्य च सम्बन्धः नास्ति। शब्दस्य अर्थस्य सम्बन्धः नास्ति चेत् शब्दः अन्यः अर्थः अन्यः, तर्हि वस्त्वन्तरं वस्त्वन्तरबोधकं न भवति। अनिरूपित हेतु विशेषं स्वप्न ज्ञानवत् यादृच्छिकं शब्दार्थ ज्ञानं न प्रमाणं भवितुमर्हति। तत्र किं भवति? शब्दस्य अर्थस्य च कश्चन सम्बन्धः स्यात्। सम्बन्धः नास्ति चेत् अयं शब्दः अमुम् अर्थं बोधयति इति व्यवस्था कथं भवति? घटशब्दः पटं बोधयतु, पटशब्दः कुड्यं बोधयतु इति प्रश्नः भवति। असति च सम्बन्धे वस्त्वन्तरस्य वस्त्वन्तरबोधकत्व असम्भवात्। ज्ञातं वा? इदानीं भवती पश्यतु, माता अस्ति, पुत्रः वर्तते, अस्याः मातुः अयं पुत्रः, अनयोः कश्चन सम्बन्धः वर्तते। अयं देवक्याः पुत्रः, कृष्णः देवक्याः पुत्रः इति व्यवहारः वर्तते। कृष्णः ताटकायाः पुत्रः इति तु नोच्यते। कुतः? देवक्याः कृष्णस्य च सम्बन्धो वर्तते किल। सम्बन्धः अस्ति चेदेव
एकस्य ज्ञानेन अपरस्य ज्ञानं भवति, देवक्याः ज्ञानेन कृष्णस्य स्मरणं भवति वा न वा? ಇದು ಸ್ಮರಣ ವಿಷಯ. ತದ್ವತ್ घटशब्दस्य घटरूपस्य अर्थस्य यदि संबंधो नास्ति तर्हि अनिरूपित हेतु विशेषं शब्दार्थ ज्ञानं यादृच्छिकं भवितुमर्हति. शब्दार्थ ज्ञानं यादृच्छिकम् इति तत्र आकस्मिकम् आकस्मिकं तत्र शब्दज्ञानम् अर्थज्ञानं च आकस्मिकं भवति. आकस्मिकं नाम कारणरहितं. लोके कारणरहितं किमपि नास्ति. आगन्तुकं कारणरहितं किमपि न भवति. अतएव ग्रन्थकारः सम्यक् उक्तवान् अनिरूपित हेतुविशेषम्. अनिरूपित हेतुविशेषम्. अस्य अयं हेतुः इति निरूपणं नास्ति इति न प्रमाणं भवति. तत्र प्रश्नः शब्दार्थज्ञानम् इति शब्दः वर्तते. शब्दज्ञानम् अर्थज्ञानं च प्रमाणं न भवितुमर्हति. एतेषां सिद्धान्ते शब्दज्ञानम् अपेक्षितम्, अनन्तरं पदार्थज्ञानम् अपेक्षितम्, अनन्तरं वाक्यार्थज्ञानं भवति. पदार्थाः एव ज्ञाताः कारणम् इति एते वदन्ति. अतः शब्दज्ञानम् अर्थज्ञानं च तत्र अनिरूपितहेतुविशेषं प्रमाणं न भवितुमर्हति. अथवा शब्दस्य अर्थः शब्दार्थः, शब्दार्थज्ञानं प्रमाणं न भवितुमर्हति इति वा उच्यतां. पदार्थः एव कारणमिति एतेषां मतं किल इति. यादृच्छिकं स्वप्रज्ञानवत् इत्युक्तं. स्वप्रज्ञाने यादृच्छिकम् इत्यस्य विवरणं स्वप्रज्ञानवत् इति. यदृच्छा नाम अदृष्टं. यदृच्छा अदृष्टम् इत्यर्थः. तदेतत् काकताळीयम् अवितर्कितसम्भवम् इति वर्तते अलङ्कारग्रन्थे. तत्र यदृच्छा नाम अदृष्टं. झटिति अस्माकं सविधे कश्चन आगच्छति, आगत्य भवतां कृते धनं दातव्यं मम इति मम इच्छा, मम सविधे स्वल्पं धनम् अस्ति, 1 कोटि रूप्यकाणि सन्ति, स्वीकरोतु इति ददाति चेत् यदृच्छा भवति. कश्चित् आगत्य अस्माकं सकाशात् अस्वीकृत्य गच्छेत् चेत् वरं, न पृच्छेत् चेत् वरं, यदृच्छा. तत्र किं कारणं वक्तुं शक्यते भवता? अदृष्टमेव कारणं. स्वप्नज्ञानवत् स्वप्ने बहवः पदार्थाः अस्माभिः अनुभूयन्ते. अयम् अनुभवः यादृच्छिकः. तद्वत् स्यात् यदि सम्बन्धः वर्तते, मृद्घटयोः सम्बन्धः, मृता मृदा घटो भवति. अयं सम्बन्धः ज्ञायते वा? मृदा घटः भवति. लौकिकस्तु व्यवहारः असत्यपि शब्दप्रामाण्ये प्रमाणान्तरवशात् कथञ्चित् संगच्छेत अपि. भो शब्दस्य प्रामाण्यं किमर्थं मास्तु? लौकिकव्यवहारः सर्वोऽपि संगच्छते. कथं? कश्चन वदति नद्यास्तीरे 5 फलानि सन्ति इति वदति. वक्तुः अर्थज्ञानम् अनुमाय, वक्तृबुद्धिम् अनुमाय अस्माभिः कथञ्चित् व्यवहारः कर्तुं शक्यते. अयं पुरुषः नदीतीरवृत्ति 5 फल विषयक ज्ञानवान् एतादृश शब्दप्रयोक्तृत्वात् इति किमपि आकाङ्क्षादिवत् शब्दप्रयोक्तृत्वात् इत्यादि अनुमानेन अर्थज्ञानं सम्पाद्यते, अनुमीयते. अस्माभिः अर्थज्ञानम् अनुमीयते. अर्थज्ञानस्य विषयः अर्थः कथञ्चित् सम्पाद्येत अपि. शब्दस्य प्रामाण्यं नास्ति चेदपि चिन्ता नास्ति लोके. परन्तु वेदे का गतिः? वैदिकस्तु व्यवहारः शब्दैकशरणः. तर्हि वैदिकव्यवहारः अनादर्तव्यः स्यात्, निर्मूलत्वात्. तत्र पुरुषो नास्ति किल. अत्र तु पुरुषः अस्ति, पुरुषस्य बुद्धिः अनुमीयते इति. स्यादेवं यदि असम्बन्धः शब्दार्थयोः सम्बन्धः नास्ति चेत् भवदुक्तं सर्वं स्वीक्रियते. अस्ति तु सम्बन्धः प्रत्यायकत्वलक्षणः. तत्र अस्ति शब्दार्थयोः सम्बन्धः नास्ति. शब्दार्थयोः सम्बन्धः नास्ति इति भवता उक्तं. तदानीम् एते क्लेशाः भवन्ति, भवन्तु. परन्तु सम्बन्धः अस्ति किल. कः सम्बन्धः? प्रत्यायकत्वलक्षणः सम्बन्धः. शब्दः प्रत्यायकः, अर्थः प्रतीयते इति. असत्येव सम्बन्धान्तरे स्वभावत एव शब्दस्य अर्थस्य
शब्द अर्थस्य प्रत्यायकः अर्थश्च प्रत्यायी इत्ययमेव सम्बन्धो भविष्यति। अन्य सम्बन्धः कोऽपि नास्ति। तत्र अयमेव विषयः श्रीभाष्ये उक्तः सम्बन्धान्तर आदर्शनात्। तत्र अन्य सम्बन्धः नास्ति। स्वाभाविकः प्रत्याय प्रत्यायक भावः वर्तते। शब्दः स्वभावतः एव प्रत्यायकः, अर्थस्तु स्वभावतः एव प्रत्याय्यः इति अयं सिद्धान्तः यच्च इदम् इन्द्रिय लिंगादिवत् सन्निकर्ष व्याप्त्यादि संबंध अनपेक्षम् अर्थ प्रतिपादनम् इदमेव अभिधानम् इत्युच्यते। तद उच्यते इंद्रियं तावत् सन्निकर्षम् अपेक्षते। इंद्रियं सन्निकर्षम् अपेक्षते। लिंगं धूमादिकं व्याप्तिम् अपेक्षते। सन्निकर्षमपि नापेक्षते शब्दः, व्याप्तिमपि नापेक्षते शब्दः। तत्र सन्निकर्ष व्याप्त्यादिकं नापेक्षते शब्दः, परन्तु अनपेक्षैव अर्थं प्रतिपादयति। इदमेव अर्थ प्रतिपादनम् अस्ति किल, इदमेव अभिधानं भवति। मया पूर्वमेव उक्तम्, इदानीमपि उच्यते, शब्दः अर्थं स्मारयति इति नैयायिकपक्षः, शब्दः अर्थम् अभिधत्ते इति एतेषां पक्षः। स्मारणम् अन्यत्, अभिधानम् अन्यत्। पदैरभिहिताः पदार्थाः इति वदन्ति एते। अभिहिताः इत्युक्तौ स्मृताः इति अर्थः न। स्मरणापेक्षया विलक्षणमेव अभिधानम्, इदं तु ज्ञातव्यम्। तदेव च संज्ञा संज्ञित्वम्। इदम् अभिधानमस्ति किल, इदमेव अभिधानं संज्ञा संज्ञी भावः, पदार्थ शब्दार्थ भावः, अथवा एवं वाच्यवाचक भावः। संज्ञा संज्ञित्वं नाम वाच्यवाचक भावः। तेन उच्यते संज्ञा संज्ञ संलक्षण संबंधः। वाच्यवाचक भावः पदपदार्थयोः संबंधः। पदं वाचकम्, अर्थः वाच्यः। किं पुनः शब्दस्य अर्थ प्रतिपादने प्रमाणम्? शब्दः अर्थं प्रतिपादयति, तत्र किं प्रमाणं? शब्दानन्तरम् अर्थप्रतिपत्तिरेव प्रमाणं। शब्द श्रूयते, अर्थः ज्ञायते, तदेव प्रमाणम्। ननु इयम् अभिप्राय अनुमानद्वारेण इव उपन्ना नेति ब्रूमः। प्राभाकरः प्रत्यवतिष्ठते। वक्तृ अभिप्रायम् अनुमास्यामः। शब्द श्रूयते, नद्यास्तीरे पंचफलानि सन्ति इति शब्द श्रूयते। शब्दश्रवणानन्तरं वक्तुः अभिप्रायः अस्माभिः अनुमीयते। ननु इयम् अभिप्राय अनुमानद्वारेणैव उपपन्ना नेति ब्रूमः। अर्थ अभिप्राय शून्येनापि स्वापाद्यवस्थायां परवश प्रयुक्तेरपि शब्दैः अर्थ प्रतिपत्ति दर्शनात्। तत्र किम् अर्थ अभिप्राय शून्यः कश्चन पुरुषः, सः सुप्तः, स्वाप परवश प्रयुक्तैः परवशः जातः। परेण कारणेन सः किं करोति? परवश प्रयुक्तैः अपि शब्दैः परवशेन तेन शब्दाः प्रयुक्ताः अर्थप्रतिपत्तिः जायते। तत्र माळविकाग्निमित्रम् इति ग्रन्थः, नाटकं कालिदासस्य। तत्र माळविका इति नायिका, सा राजा, तस्य नाम न स्मर्यते, राज्ञः प्रथमपत्नी धारिणी इति। इयं माळविका धारिण्या शिक्ष्यते, नाट्ये शिक्ष्यते। इरावती इति तस्य राज्ञः द्वितीय पत्नी। इयं माळविका राज्ञः दृष्टौ न पतेत्, यतः तदानीं तृतीय पत्नी भविष्यति। सा तु प्रथमपत्नी इदानीं मास्तु इति चिन्तयति। सर्वं भवतु, तत्र विदूषकः भवति सर्वत्रापि। सः शयानः एवं ब्रूते, हे माळविके त्वम् इरावतीम् अतिक्रान्ता भव इति सः वदति स्वापावस्थायां। माळविके त्वम् इरावतीम् अतिक्रान्ता भव इति वदति। तदानीं तत्र इरावती आगच्छति, शृणोति, अरे स्वापदशायाम् अपि मां न्यूनतया भाषते वा इति तं ताडयति। अन्यः विषयः। किमर्थं वदामि? स्वापदशायां सः प्रयुक्तवान्, अर्थज्ञानं जातं किल तस्याः, अत एव किल निन्दति, ताडयति।
भवता किम् उच्यते अर्थप्रतिपत्तिः अभिप्रायेण भवति इति अभिप्राय अनुमानेन वक्तृज्ञान अनुमानेन वक्तृ अभिप्राय अनुमानेन अभिप्रायो नाम तात्पर्यं तात्पर्य अनुमानेन वा अर्थज्ञानं भवति इति भवता उक्तं तथा नास्ति तथा इदं तु लौकिक इदानीन्तनकाले तु एवं वर्तते कश्चन अपराधं कृतवान् चेत् अपराधी भवति चेत् तस्य विषये टेस्ट कुर्वन्ति किल नार्कोटिक् वा किमपि टेस्ट अस्ति कोऽपि शब्दः वर्तते तदानीं सः तावत् अभिप्रायेण वदति वा सर्वं वक्ष्यति मया एवं कृतं तत्र धनं स्थापितम् अत्र धनं स्थापितम् इति वदति तथा पुरुषान्तरकृतम् अपौरुषेयं वा वेदवाक्यम् अनर्थज्ञैरपि प्रयुज्यमानं व्युत्पन्नानाम् अर्थबुद्धिं जनयत्येव तस्मात् प्रत्यायकः शब्दः एवं पश्यतु पुरुषान्तरकृतं पुरुषान्तरेण वेदवाक्यं कृतम् अपौरुषेयं वा भवतु सिद्धान्तरीत्या अनर्थज्ञैरपि प्रयुज्यमानम् अर्थज्ञानं विनापि प्रयुज्यते उदाहरणं तत्र कालिदासस्य वाक्यं रघूणाम् अन्वयं वक्ष्ये तनुवाग् विभवोऽपि सन् इति अस्य अर्थः मया न ज्ञायते मया एवमेव पठ्यते तत्र पुरतः विद्यमानः पंडितः अर्थं जानाति वा न वा अहं न रचयिता रचयिता तु कालिदासः किल मम अभिप्रायं ज्ञात्वा अन्यः जानाति वा पुरुषान्तरकृतम् अपौरुषेयं वा अपौरुषेयं नाम इदानीं वेदवाक्येषयत्वा इति वेदवाक्यं वर्तते वेदवाक्यं तावत् परम्परया पठ्यते अनिज्ञातकर्ता नास्ति अत्र वेदवाक्यं पठ्यते किल यः भाष्येषु अधिकृतः वर्तते सः वेदवाक्यं शृणोति चेत् अर्थज्ञानवान् भवति वा न वा यः वेदपारायणं करोति तस्य अभिप्रायः अस्ति वा अयं शब्दः अमुम् अर्थं बोधयतु इत्यस्य किमपि नास्ति तस्मात् प्रत्यायकः शब्दः किमिति तर्हि प्रथमश्रवणे न प्रत्याययति तर्हि प्रत्यायकत्वम् अस्य स्वभावश्चेत् प्रप्रथमं शृणुमः वाक्यं प्रत्ययः भवति वा सहकारी विरहात् सहकारी नास्ति किं सहकारी संज्ञात्वग्रहणमपि शब्दस्य अर्थं प्रत्ययतः अंगं नेत्रस्यैव आलोकः तत्र शब्दः अर्थं प्रत्याययति तत्र संज्ञात्वग्रहणम् अपेक्षितं वाचकत्वग्रहणम् अपेक्षितम् अयं शब्दः अस्य अर्थस्य वाचकः इति संज्ञात्वग्रहणमपि अपेक्षितं शब्दस्य अर्थं प्रत्यायतः इति किल पाठः प्रत्ययतः इति अस्ति प्रत्यायतः इति स्यात् अंगं भवति सहकारी भवति कथं नेत्रस्यैव आलोकः नेत्रं घटादिकं ज्ञापयति इत्यतः घटादिकं प्रति नेत्रं ज्ञापकं भवति तावता घटादिकं प्रति ज्ञापकं भवति इति तावता अंधकारे नेत्रं घटं प्रकाशयति वा न तेन यः पुरुषान्तरेभ्यः अयं शब्दः अस्य संज्ञा इति ज्ञातवान् यः पुरुषान्तरेभ्यः अयं शब्दः अस्य संज्ञा इति ज्ञातवान् तस्यैव प्रत्याययति नान्यस्येति न दोषः ज्ञातुं वा नन्वेवमस्तु नाम सम्बन्धः अस्तु स तु पौरुषेय इति तदुक्त्यैव आपन्नं सम्बन्धः शब्दार्थयोः सम्बन्धः अस्तु स तु पौरुषेय इति तदुक्त्यैव आपन्नं तव उक्त्यैव पौरुषेय इति इदानीं लब्धं किं शब्द पुरुषान्तरेभ्यः अयं शब्दः अस्य संज्ञा इति ज्ञातवान् इत्युक्तं किल तर्हि देवदत्तः तत्र गोशब्दस्य अर्थं न जानाति यज्ञदत्तस्य सविधे पृष्टवान् यज्ञदत्तः उक्तवान् अरे गोशब्देन गौर्बोद्धव्यः गोशब्देन गौर्बोद्धव्यः इति सः वदति तर्हि पुरुषकृतम् इदं संज्ञात्वम् अयं वाचकभावः पुरुषकृतः इति लभ्यते किल इति चेत् तथा किल भवता एव उक्तं तथा हि न हि शब्दस्य अर्थेन संयोग तादात्म्यादि सम्बन्धः किन्तु प्रत्यायकत्वं तच्च पुरुषाधीनम् इत्युक्तं भवता एव उक्तं पुरुषः एव वदति
अयं शब्दः अमुम् अर्थं बोधयति इति। अतः देवदत्तादिशब्दस्यैव अस्य अर्थस्य इयं संज्ञेत्येवं सम्बन्धे कृते पश्चात् शब्दस्य अर्थप्रतिपादनम् इति सिद्धं पौरुषेयत्वं। ज्ञायते एव देवदत्तादिशब्दस्य इव इत्युक्तं। देवदत्तः इति शब्दः पित्रा कृतः। देवदत्तः इति शब्दः पित्रा कृतः किल। इदानीन्तनकाले नामकरणं तु कथं कुर्वन्ति? माता करोति, माता, रमेश, सुरेश, केचन शब्दाः भवन्ति, विदुर् इत्यादिकं एते शब्दाः भवन्ति। इदानीं तत्र एते शब्दाः मात्रा ते पितुः सविधे एते शब्दाः उच्यन्ते क्रियते। प्राचीनकाले तथा नासीत्। ज्येष्ठाः कुर्वन्ति, गृहस्य ज्येष्ठाः ये सन्ति ते वदन्ति अयं शब्दः इदं नाम भवतु, भगवतो नाम, भगवतः नाम भवतु इति प्राचीनकाले आसीत् किल। परन्तु पिता एव करोति। तत्र इदम् अस्ति किल, तत्र अनुष्ठानं तु पिता किल करोति। पिता नामकरणं तु पिता एव करोति। वस्तुतः तन्नाम ज्येष्ठैः उच्यते। अस्तु, तत्र अस्य अर्थस्य इयं संज्ञा इत्येवं सम्बन्धे कृते पश्चात् देवदत्तादिशब्दस्यैव इत्युक्तं। देवदत्तादिशब्दाः पौरुषेयाः एव, तत्र कोऽपि विवादः नास्ति। देवदत्तादिशब्दाः पौरुषेयाः इत्यत्र विवादः कोऽपि नास्ति। परन्तु घटपटादिशब्दाः वर्तन्ते किल, सार्वलौकिकाः शब्दाः, तेषां शब्दानां विषये तथैव रीतिः। कश्चन वदति घटशब्दः कम्बुग्रीवादिमन्तमर्थं बोधयतु इति। एवं सम्बन्धे कृते सति पश्चात् शब्दस्य अर्थप्रतिपादनम् इति सम्बन्धाक्षेपः। पूर्वाक्षिप्तं सम्बन्धनित्यत्वम् असमाधाय इदानीं सम्बन्धाक्षेपः इत्यत्र फुल् स्टाप् वाक्यं पूर्णं। पूर्वाक्षिप्तं सम्बन्धनित्यत्वम् असमाधाय, तत्र सम्बन्धनित्यत्वं पूर्वम् आक्षिप्तं। सम्बन्धो नित्यः इति, सम्बन्धः नित्यः इति पूर्वम् आक्षिप्तम् इत्यंशः आक्षिप्तः। औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धः इति सम्बन्धस्य नित्यत्वम् उक्तम्। इदं सम्बन्धनित्यत्वम् असमाधाय, इदं सम्बन्धनित्यत्वस्य समाधानम् अनुक्त्वा भाष्यकारः किं कृतवान्? अथ गौर् इत्यत्र कः शब्दः? अथ गौर् इत्यत्र कः शब्दः? अथ प्रस्तावः गौर् इत्यत्र गः शब्दः, गौः इति उच्यते किल, तत्र कः शब्दः इति प्रश्नः कृतः। कया संगत्या केन वा प्रयोजनेन शब्दस्वरूपं निरूप्यते? इदानीं शब्दस्वरूपं निरूपयति। किं पृष्टं? शब्दार्थसम्बन्धस्य नित्यत्वं भगवता सूत्रकारेण उक्तं, तत् न संगच्छते इति पृष्टे अथ गौर् इत्यत्र कः शब्दः? गकार औकार विसर्जनीया इति भगवान् उपवर्षः इति समाधानं तस्य। शब्दस्वरूपं कया संगत्या उच्यते, केन प्रयोजनेन उच्यते? संगतिः का, प्रयोजनं किं? तत्र संगतिस्तावत् प्रासंगिकी संगतिः। स्मृतस्य उपेक्षा अनर्हत्वं संगतिः। संगतिः संबंध प्रस्तावात् संबंधिनोरपि शब्दार्थयोः प्रस्तुतत्वात् तत्स्वरूपं निरूप्यते। संबंधः प्रस्तूयते, संबंधः प्रस्तुतश्चेत् संबंधिनोरपि शब्दार्थयोः प्रस्तावः भवति। संबंधः प्रस्तुतः, तर्हि संबंधिनोरपि शब्दार्थयोः प्रस्तावः जातः। संबंधिनोः अपि शब्दार्थयोः प्रस्तावः जातः। अतः तत्स्वरूपं निरूप्यते, तत्स्वरूपं संबंधस्वरूपं निरूप्यते, शब्दस्वरूपं निरूप्यते। अत्र संबंधिनौ विहाय संबंधो भवति वा? संबंधिनौ विहाय संबंधः न भवति। संबंधिनोरपि शब्दार्थयोः प्रस्तुतत्वात् तत्स्वरूपं निरूप्यते। अवगतं वा? प्रयोजनं किम् इति चेत् तदवयवाश्रितानाम् ऊहादीनां सत्यत्वं। कश्चन श्लोकः उच्यते, कश्चन श्लोकः वार्तिके उक्तः। शब्दस्वरूपस्य नित्यत्वं निरूप्यते चेत् को लाभः इति चेत् ऊहादीनां सत्यत्वं। शब्द अवयवः
शब्द अवयवः अग्नये जुष्टं निर्वपामि तत्र अग्नये इति शब्द अवयवः तत्र सूर्याय इति ऊहः क्रियते सौर्ययागे क्रियते किल तत्र अवयवाश्रितः ऊहः आदिपदेन बाधादिकं भवति कदाचित् बाधा अपि भवति ऊहः भवति कुत्रचित् व्रीहीणां मेधसुमनस्य मानः इत्यस्ति यवप्रयोगे व्रीहीणां मेधसुमनस्य मानः इति नास्ति तस्य लोपः एव अन्वयः न भवति किल व्रीहीणां मेध व्रीहिसार इत्यर्थः यवेन पुरोडाशः कृतश्चेत् व्रीहीणां मेध सुमनस्य मानः इति वक्तुं न शक्यते इदं सर्वं सत्यम् अत्र तदवयवाश्रितानाम् इत्युक्ते शब्दशब्देन वाक्यमुच्यते वा एवं वाक्यमुच्यते समीचीनं सामान्यतः शब्दशब्देन शास्त्रे वाक्यमेव उच्यते नैयायिकाः एव कुत्रचित् शब्दपदेन पदं वदन्ति परन्तु अत्रापि शब्दार्थसम्बन्धः इति प्रयुक्तं किल तत्रापि शब्दशब्देन पदमेव उच्यते पदत्वेन व्यवहारः क्वचित् वाक्यत्वेन एवं सामान्यतः शब्दशब्दः शास्त्रेषु शब्दः प्रमाणम् इत्यस्ति किल तादृशस्थले वाक्यमेव उच्यते वाक्यं प्रमाणम् इति उच्यते निरवयवैः वाक्ये पदे वा वाक्यं निरवयवं भवति पदं निरवयवं भवति तदेव वाचकम् इत्युक्तौ अवयवाः मृषा भवन्ति अवयवाः मिथ्या भवन्ति तर्हि ऊहादिकं अवयवाः मिथ्या चेत् अवयवाश्रित ऊहादिकमपि मिथ्या भवेत् अवयवाश्रितम् ऊहादिकमपि मिथ्या भवेत् किञ्च सम्बन्धसिद्ध्यर्थम् अवश्यं वर्णानां वाचकत्वं समर्थनीयम् सम्बन्धसिद्ध्यर्थं वर्णानां वाचकत्वं समर्थनीयम् अत्र किं भवति यदि भवान् वाक्यम् असत्यम् इति मन्यते तर्हि बौद्धपक्षमाश्रित्य वाक्यम् असत्यम् इति मन्यते अथवा वैयाकरणपक्षम् आश्रित्य स्फोटः स्वीक्रियते अन्यत् सर्वं मृषा असत्यम् इति स्वीक्रियते तर्हि तु किं भवति ऊहादिकं सर्वमपि मृषा भवेत् ऊहादिकं सर्वमपि मिथ्या भवेत् अस्तु उपरि पंक्तिरस्ति सम्बन्धसिद्ध्यर्थम् अवश्यं वर्णानां वाचकत्वं समर्थनीयम् अन्यथा हि तेषां प्रत्येकं संगत्यभावात् वाचकत्व अनुपत्तिम् आकलयतां स्फोटस्य च शशविषाणायमानस्य दूरनिरस्तं वाचकत्वम् इति सम्बन्ध एव वाच्यवाचकभावः निराधारत्वात् न स्यात् नतरां नित्यत्वम् इति वदति वर्णान् प्रथमतः सम्बन्धः साधनीयः सम्बन्धः सिद्ध्यति चेदेव सम्बन्धः नित्यो वा न वा इति विचारः कर्तुं शक्यते सम्बन्धसिद्ध्यर्थं वर्णानां वाचकत्वं समर्थनीयं वर्णानां वाचकत्वं न समर्थ्यते चेत् का अनुपत्तिः चेत् प्रश्नः एवं वर्तते प्रत्येकं वर्णानां संगतिः नास्ति गौः इत्यस्ति गकारस्य अर्थेन सह सम्बन्धः अस्ति वा औकारस्य साक्षात् अर्थेन सह सम्बन्धः अस्ति वा नास्ति प्रत्येकं वर्णानां संगतिः नास्ति वाचकत्वं नास्ति वाचकत्वम् आकलयतां वाचकत्वं नास्ति तर्हि वर्णाः अवाचकाः स्युः वर्णानां वाचकत्वं समर्थनीयं वर्णानां वाचकत्वं न स्यात् एवम् अनुपत्तिर्भवति भवतु स्फोटः एव वाचकः भवतु अत्र अखण्डवाक्यस्फोटः इत्युच्यते अखण्डवाक्यस्फोटः पदस्फोटः वर्णस्फोटः इत्यादिकं तु उपवादनार्थम् उच्यते वस्तुतः अखण्डवाक्यस्फोटः अष्टविधः स्फोटो वा न जाने अस्ति अखण्डवाक्यस्फोटः एव तात्पर्यविषयः इति नागेशः उक्तवान् तत्र अखण्डवाक्यस्फोटः भवति परन्तु अयं स्फोटः अस्माभिः न स्वीक्रियते शशविषाणायमानस्य शशविषाणः यदि भवति तर्हि स्फोटोऽपि भवति अतः दूरनिरस्तं वाचकत्वं स्फोटस्य वाचकत्वम् अपि नास्ति तर्हि वाच्यवाचकभावः सम्बन्धः इति भवता उच्यते किल वाच्यवाचकभावः निराधारत्वात्
किन्निष्ठः वाच्यवाचकभावः कः वाचकः कुत्र वाचकत्वम् इत्येव वक्तुं न शक्यते चेत् तदनन्तरं वाच्यवाचकभावः नित्यो वा न वा इति विचारः नतरां नित्यत्वम् इति तत्सिद्ध्यर्थं वर्णानां वाचकत्वं समर्थयितुं शब्दस्वरूपं निरूप्यते शब्दस्वरूपं निरूप्यते किं किं गौरित्यत्र वर्णा एव शब्दः उत तेभ्यः अर्थान्तरमित्येव प्राधान्येन निरूप्यते तत्र वर्णा एव शब्दो वा तदपेक्षया अतिरिक्तं किञ्चित् अस्ति वा इति निरूप्यते इदं वाक्यं पश्यन्तु अनन्तरवाक्यं वर्ण अवयव गत्व गोशब्द अवयवि जाति निराकरणं तु प्रासंगिकं तत्र वदति वर्ण अवयव गोत्व वर्ण अवयव गत्व गोशब्द अवयवि जाति निराकरणं बहूनि अत्र निराक्रियन्ते किं किं निराक्रियते वर्ण अवयवाः वर्णः तावत् वर्ण अवयवः नाम वर्णावयवः एकक्षणं तत्र वर्णाः अवयवाः इति मतं गोशब्द वर्णः अवयवाः गत्वं जातिः गोशब्दः अवयवी पंक्तिः विषयः अयमस्ति अत्र गत्वं जातिः इति अत्र निराक्रियते अनन्तरं समीचीनं सम्यगेव अस्ति तत्र वर्णाः अवयवाः गत्वं जातिः गोशब्दः अवयवी एवं प्रक्षाः अत्र निराकृताः अत्र गत्वजातिः निराक्रियते गोशब्दत्वजातिरपि निराक्रियते गत्वजातिः निराक्रियते गोशब्दत्वजातिरपि निराक्रियते गत्वजातिः निराक्रियते गोशब्दत्वजातिरपि निराक्रियते अभिप्रायः ज्ञायते वा तत्र किम् उच्यते वर्णाख्यः यः अवयवः तत्र गत्वजातिः वर्तते इति पक्षः निराक्रियते गोशब्दः यः अवयवी तत्र जातिः वर्तते गोशब्दत्वम् इति जातिः वर्तते इति पक्षोऽपि निराक्रियते अनारब्धे तु गोशब्दे गोशब्दत्वं कथं भवेत् इति वार्तिकं गोशब्दत्वं तावत् जातिः नास्ति इति एतत् सर्वम् अत्र वयं वदामः तत्र वर्णानामपि पुद्गलाख्यान् अवयवान् आर्हताः सङ्गीरन्ते तत्र वर्णावयवा इति अस्ति किल वर्णाः अवयवाः गोशब्दः अवयवी इति पक्षः खण्ड्यते वर्णानां शब्दानां च अवयव अवयवीभावः वर्तते इति खण्ड्यते वर्णानाम् अवयवाः सन्ति इत्यपि पक्षः वर्तते तदेव अत्र वदति वर्णा एव शब्द इति अवधारण समर्थनार्थं वर्णा एव शब्दः इति अस्माकं सिद्धान्तः तत्र वर्णानामपि पुद्गलाख्यान् अवयवान् आर्हता सङ्गीरन्ते आर्हताः नाम जैनाः वर्णानामपि पुद्गल सम्यकान् अवयवान् वदन्ति तत्तु अवयव अनुपलम्भादयुक्तं वर्णेषु कः अवयवः उपलभ्यते यथा पटे तन्तवः अवयवाः उपलभ्यन्ते तद्वत् अवयवाः उपलभ्यन्ते वा वर्णेषु प्रत्यक्षेण तावत् अवयवान् उपलभ्यन्ते वर्णेषु साकल्य वैकल्य ग्रहणाभावात् प्रत्यक्षेण वर्णावयवाः न उपलभ्यन्ते न हि वर्णेषु साकल्य वैकल्य ग्रहणम् अस्ति अयं वर्णः सकलः भवति सकलः गकारः मया श्रुतः विकलः गकारः श्रुतः इत्यादि नास्ति लोके इति नानुमानेन तैः सह कस्यचित् लिङ्गस्य सम्बन्धग्रहणाभावात् अनुमानेन वर्णावयवाः गृह्यन्ते इत्यपि वक्तुं न शक्यते तत्र अनुमानेन वर्णावयवाः गृह्यन्ते इति चेत् तत्र व्याप्तिः वक्तव्या किल व्याप्तिः वक्तव्या इति न च सामान्यतो दृष्टम् उक्तं सामान्यतो दृष्टम् अनुमानं न हि यद्यद् वस्तु तस्य अवश्यम् अवयवैर्भवितव्यं परमाणूनां निरवयवत्वात् तत्र सामान्यतो दृष्टं नाम सामान्यतो व्याप्तिग्रहणम् इच्छादिभिः आत्मा अनिमीयते
इच्छादिभिः आत्मन यत्र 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 इच्छा वर्तते तत्र तादात्म्येन आत्मा वर्तते इति अनुमानम् इति व्याप्तिग्रहणं नास्ति। तथा व्याप्तिग्रहणम् अस्ति चेत् आत्मनः साधनमेव अनावश्यकम्। पश्यतु, इच्छादयः तत्र सन्ति, सः आत्मा भवति इति दृष्टान्तः अनेन प्रदर्शयितुं शक्यते चेत् किमर्थम् आत्मा साधनीय? ज्ञातः किल। अतः सामान्यतो दृष्टानुमानम्। इच्छादयः गुणाः, गुणाश्च द्रव्यसंस्थानाः, तद् यदेषाम् आत्मा तद् यदेषाम् आश्रयः स आत्मा इति। इयं न्यायभाष्यपङ्क्तिः। अथ तत्पूर्वकं त्रिविधम् अनुमानम् इति स्थले अस्याः पङ्क्तेः भागशः छाया सिद्धित्रये वर्तते। यामुनाचार्याणां सिद्धित्रये वर्तते। कथं प्राचीनाः शब्दतः अनुवदन्ति इति आश्चर्यमस्ति तदेव। एवं तत्र सर्वेष्वपि ग्रन्थेषु वर्तते। भाष्येपि भाष्ये वर्तते, श्रीभाष्ये वर्तते, वेदान्तैशिकग्रन्थेषु वर्तते, शाङ्करभाष्ये वर्तते। शबरस्वामी वाक्यं भागशः अनुदितं वर्तते। अत्र पश्यतु, शास्त्रदीपिकायामपि शबरभाष्ये वाक्यम् अनुद्यते। तत्र भाग सामान्यतो दृष्टं नाम इच्छादिभिः साक्षात् आत्मना सह व्याप्तिग्रहणं नास्ति, परन्तु गुणानां द्रव्येण सह व्याप्तिग्रहणम् अस्ति किल। तेन आत्मानुमानं यथा भवति तद्वत् यद् यद् वस्तु तत् तस्य अवश्यम् अवयवाः भवन्ति इति अनुमानं वा इत्येतत् तथा नास्ति। परमाणूनां निरवयवत्वात् तेऽपि सावयवा इति चेत् तदवयवा अपि तथा स्युः। ततः परमपि तथेति एकस्यैव माशावयविनः अनन्तावयवित्वं स्यात्। इदं भवन्तः जानन्त्येव। परमाणूनामपि अवयवाः स्वीक्रियन्ते चेत् तेषामपि अवयवाः इति कृत्वा माशाख्य अवयवी एकः अनन्तावयवी स्यात्। अनन्तावयवी अनन्ताः अवयवाः यस्य सः अनन्तावयवी स्यात्। ततश्च एकेनैव माशेन तिलेन वा सर्वं जगद्व्याप्येत। एकेन माशेन तिलेन वा सर्वं जगद्व्याप्येत। अनन्तैः अवयवैः मूर्तैः अन्योन्यस्य अवकाशम् अप्रयच्छद्भिः अनन्तदेशव्याप्तेः। तत्र माशस्य तिलस्य अवयवाः अनन्ताः इत्युक्तौ तस्य अवधिरेव नास्ति इत्युक्तौ व्यापकत्वं स्यात्। अनन्तैः अवयवैः मूर्तैः अन्योन्यस्य अवकाशम् अप्रयच्छद्भिः इति। ते अवयवाः अनन्ताः एकत्र न भवेयुः। मूर्तानां समानदेशतः विरोधः इति कश्चन न्यायः। एकस्मिन्नेव स्थले मूर्तद्वयं न भवति। एते अवयवाः अनन्ताः, तर्हि एकस्य स्थाने अन्यः अवयवः न भवितुम् अर्हति। तर्हि किं भविष्यति? अनन्तदेशव्याप्तिः स्यात्। तस्मात् निरवयवाः परमाणवः वर्णाश्च, परमाणवः निरवयवाः वर्णाश्च निरवयवाः, तथा गत्वजातिः औत्वजातिश्च निष्प्रमाणिकैव। गोत्वम् इत्यत्र ग औ इत्यस्ति किल। ननु तत्र पृच्छति द्रुत विलम्बित मध्येषु उदात्त अनुदात्त स्वरितेषु सानुनासिक निरनुनासिकयोः ह्रस्व दीर्घप्लुतेषु च प्रत्यभिज्ञायमाना जातिः कथं नास्ति इति शक्यते अभिधातुम्। एकः गकारः द्रुतः विलम्बितः, मध्यः, अनन्तरम् उदात्तः अनुदात्तः स्वरितः, अनुनासिकः अनुनुनासिकः, अनन्तरं दीर्घः ह्रस्वः प्लुतः। सर्वत्रापि गकारः इति प्रतिभिज्ञा वर्तते किल। सर्वत्र प्रतिभिज्ञा वर्तते किल। तत्र अनेकेषु घटेषु घटः घटः इति बुद्धिर्भवति इति कृत्वा घटत्वजातिः स्वीक्रियते चेत् उदात्तादिषु सर्वेषु गकारेषु गः गः इति ज्ञानं भवति चेत् तर्हि गत्वजातिः कुतः न स्वीक्रियते इति चेत् सत्यम् अस्ति प्रतिभिज्ञा। सा तु व्यत्येकत्वादेव उपपन्ना। गकारः एक एव। उदात्त अनुदात्तादिभेदेन गकारः भिन्नः नास्ति। द्रुतादिभेदावभासस्तु द्रुताद्यवस्था भेदावलम्बनः न व्यक्तिभेदम् आपादयितुम् अलं भवति। द्रुत विलम्बितादिकम् अस्ति किल। सादिञ्चने इत्युक्तौ विलम्बितं भवति। सादिञ्चने इत्युक्तौ
द्रुतं भवति, उभयत्रापि सा भवति किल। तत्र द्रुतादिभेदावभासस्तु द्रुताद्यवस्थाभेद अवलम्बनः। तत्र किं भवति, द्रुतादि अवस्था तु ध्वनिप्रयुक्ता अवस्था, व्यक्तिः शब्दव्यक्तिः एकैव इति उच्यते। श्वः पश्यामः।